दकारादि श्री दत्तात्रेय अष्टोत्तर शतनाम स्तोत्रम्। दत्तं वन्दे दशातीतं दयाब्धिदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दानप्रियं दावं दासत्रं दारवर्जितं दिक्पं दिवसपं दिक्स्थं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दितिजार्चितं दीनपं दीधितिं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमम् दुग्नेर्यं दुर्ग्रहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासोऽग्र्यं दुरासदं दूतं दूतप्रियं दूष्यं दूष्यत्रं दूरदर्शिपं दूरं दूरतमं दूर्वाभं दूराङ्गं च दूरगम् देवार्चं देवपं देवं देयज्ञं देवतोत्तमं देवज्ञं देहिनं देशं देशिकं देहि जीवनं दैन्यं दैन्यहरं दैवं दैन्यदं दैविकान्तकं दैतघ्नं दैवतं दैर्घ्यं दैवघ्नं दैहिकार्तिदं दोषघ्नं दोषदं दोषं दोषित्रं दोर्द्वयान्वितं दोषघ्नं दोहपं दोषेड्बन्धुं दोर्जज्ञं च दोहदं दौरत्मघ्नं दौर्मनस्यहरं दौर्भाग्यमोचनं दौष्टत्र्यं दौष्कुल्यदोषहरं दौहृद्यभञ्जनं दण्डज्ञं दण्डिनं दण्डं दम्भज्ञं दम्भिशासनं दन्तास्यं दन्तुरं दंशिघ्नं दण्ड्यज्ञं च दण्डदम् अनन्तानन्तनामानि सन्ति तेऽनन्तविक्रम वेदोऽपि चकितो यत्र नृर्वाग् हृद्दूरका इति श्री परमहंस परिव्राजकाचार्य श्री वासुदेवानन्द सरस्वती विरचितं दकारादि दत्तात्रेय अष्टोत्तर शतनाम स्तोत्रम्।